अथ श्री आदित्यहृदयस्तोत्रम् विनियोगः। ॐ अस्य श्री आदित्यहृदयस्तोत्रमन्त्रस्य श्री अगस्त्यऋषिः अनुष्टुप् छन्दः। श्री आदित्यहृदयभूतो भगवान् ब्रह्मा देवता। ॐ बीजां रश्मिमतिरिति शक्तिः। ॐ तत्सवितुरित्यादि गायत्री कीलकां निरस्ता शेषविघ्नतया ब्रह्मविद्या सिद्धौ सर्वत्र जय सिद्धौ च विनियोगः। ततो युद्धपरिश्रान्तां समरे चिन्तया स्थितां रावणं चाग्रतो दृष्ट्वा युद्धाय समुपस्थितं दैवतैष समागम्य दृष्टुमभ्यागतो रणाम् उपागम्य ब्रवीद्रा मगस्तो भगवांस्तदा राम राम महाबाहो शृणु गुह्यं सनातनं येन सर्वान् नरीन् वत्स समरे विजयस्यसि। आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनं जयावहं जपे नित्यं मक्षयं परमं शिवं सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमनम् आयुर्वर्धनमुत्तमं रश्मिमन्तं समुद्यन्तं देवासुरनमस्कृतं पूजयस्व विशस्वन्तं भास्करं भुवनेश्वरं सर्वदेवात्मको हेषा तेजस्वी रश्मिभावनः एष देवासुरगणा लोकान् पाति गभस्तिभिः एष ब्रह्मा च विष्णुश्च शिवः स्कन्दः प्रजापतिः महेन्द्रो धनदः कालो यमः सोमो ह्यमां पतिः पितरो वशवो साध्या हशनो मरुतो मनुः वायुर्वहिनिः प्रजाप्राणा ऋतुकर्ता प्रभाकरः आदित्यः सविता सूर्यः खगः पूषा गभस्तिमान् सुवर्णसदृशो भानुर्हिरण्यरेता दिवाकरः हरिदश्वः सहस्रार्चिः सप्तसप्तिर्मरीचिमान् तिम्रोन्मथनः शम्भुस्त्वष्टा मार्तण्डको शुभान् हिरण्यगर्भः शिशिरस्तपनो भास्करो रविः अग्निगर्भोदिते पुत्रः शङ्खः शिशिरनाशनः व्योमनाथस्तमो भेदी ऋक्यजुः शामपारगः धनवृष्टिरपामित्रो विन्ध्यवीथिप्लवङ्गमः आतपी मण्डली मृत्युः पिङ्गलः सर्वतापनः कविर्विश्वो महातेजा रक्तः सर्वभवोद्भवः नक्षत्रग्रहताराणाम् अधिपो विश्वभावनः तेजसामपि तेजस्वी द्वादशात्मन्नमोऽस्तु ते। नमः पूर्वाय गिरये पश्चिमायाद्रये नमः ज्योतिर्गणानां पतये दीनाधिपतये नमः जयाय जयभद्राय हरस्वाय नमो नमः। नमो नमः सहस्रांशो आदित्याय नमो नमः नमोग्राय वीराय सारंगाय नमो नमः नमः पद्मप्रबोधाय मार्तण्डाय नमो नमः ब्रह्मेशानाच्युतेशाय सूर्यादित्यवर्चसे भास्वते सर्वभक्षाय रौद्राय वपुषे नमः तमोघ्नाय हिमघ्नाय शत्रुघ्नायामितात्मने कृतघ्नाय देवाय ज्योतिषां पतये नमः तप्तचामीकराभाय वहने विश्वकर्मणे नमस्तमोभिनिघ्नाय रुचये लोकसाक्षिणे नाशयत्तीश वैभूतां तदेव सृजति प्रभुः
पायत्तेष तपत्येष वर्षत्तेष गभस्तिभिः एष सुप्तेषु जागर्ति भूतेषु परिनिष्ठितः एष चैवाग्निहोत्रं च फलं चैवाग्निहोत्रिणां वेदाशकृतवश्चैव क्रतूनां फलमेव च यानि कृत्यानि लोकेषु सर्व एष रविः प्रभुः एनमापत्सु कृच्छ्रेषु कान्तारेषु भयेषु च कीर्तयन् पुरुषः कश्चिन् नावशीदति राघव पूजस्वेनमैकाग्रो देवदेवं जगत्पतिम् एतत्त्रिगुणितं जपत्वा युद्धेषु विजयस्यसि अस्मिन् क्षणे महाबाहो रावणं तं जहिष्यसि एवमुक्ता तदागस्त्यो जगाम च यथागतम् एतच्छ्रुत्वा महातेजा नष्टशोकाभवत्तदा धारयामास सुप्रीतो राघवः प्रयात्मवान् आदित्यं प्रेक्ष्य जपत्वा तु परं हर्षमवाप्नुवान् तिराच्यम्य शुचिर्भूत्वा धनुरादाय वीर्यवान् रावणं प्रेक्ष्य हृष्टात्मा युद्धाय समुपागमत् सर्वयत्नेन महता बधितश्च धृतो भवात् अथ रविर्वदन्निरीक्ष्य रामं मुदितमना परमं प्रहस्यमाणः निशिचरपति संशयं विदित्वा सुरगणमध्यगतो वचस्त्वरीति श्री आदित्याय नमः। ततो युद्धपरिश्रान्तं समरे चिन्तया स्थितं रावणं चाग्रतो दृष्ट्वा युद्धाय समुपस्थितं दैवतैष समागम्य दृष्टुमभ्यागतो रणम् उपागम्य ब्रवीद्रा मगस्तो भगवांस्तदा राम राम महाबाहो शृणु गुह्यं सनातनं येन सर्वान् नरीन् वत्स समरे विजयस्यसि आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनं जयावहं जपे नित्यं मक्षयं परमं शिवं सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमनम् आयुर्वर्धनमुत्तमं रश्मिमन्तं समुद्यन्तं देवासुरनमस्कृतं पूजयस्व विशस्वन्तं भास्करं भुवनेश्वरं सर्वदेवात्मको हेषा तेजस्मी रश्मिभावनः एष देवासुरगणा लोकान् पाति गभस्तिभिः एष ब्रह्मा च विष्णुश्च शिवः स्कन्दः प्रजापतिः महेन्द्रो धनदः कालो यमः सोमो ह्यमां पितरो वशवो साध्या हशनो मरुतो मनुः वायुर्वहिनिः प्रजाप्राणा ऋतुकर्ता प्रभाकरः आदित्यः सविता सूर्यः खगः पूषा गभस्तिमान् सुवर्णसदृशो भानुर्हिरण्यरेता दिवाकरः हरिदश्वः सहस्रार्चिः सप्तसप्तिर्मरीचिमान् तिम्रोन्मथनः शम्भुस्त्वष्टा मार्तण्डको शुभान् हिरण्यगर्भः शिशिरस्तपनो भास्करो रविः अग्निगर्भोदिते पुत्रः शङ्खः शिशिरनाशनः व्योमनाथस्तमो भेदी ऋक्यजुः शामपारगः धनवृष्टिरपामित्रो बिन्दुवीथिप्लवङ्गमः आतपी मण्डली मृत्युः पिङ्गलः सर्वतापनः कविर्विश्वो महातेजा रक्तः सर्वभवोद्भवः नक्षत्रग्रहताराणाम् अधिपो विश्वभावनः तेजसामपि तेजस्वी द्वादशात्मन्नमोऽस्तु ते नमः पूर्वाय गिरये पश्चिमायाद्रये नमः ज्योतिर्गणानां पतये
दीनाधिपतये नमः। जयाय जयभद्राय हरश्वाय नमो नमः। नमो नमः सहस्रांशो आदित्याय नमो नमः। नमोग्राय वीराय शारंगाय नमो नमः। नमः पद्मप्रबोधाय मार्तण्डाय नमो नमः। ब्रह्मेशानाच्युतेशाय सूर्यादित्यवर्चसे भास्वते सर्वभक्षाय रौद्राय वपुषे नमः। तमोघ्नाय हिमघ्नाय शत्रुघ्नायामितात्मने कृतघ्नाय देवाय ज्योतिषां पतये नमः। तप्तचामीकराभाय वहने विश्वकर्मणे नमस्तमोभिनिघ्नाय रुचये लोकसाक्षिणे नाशयत्तेष वैभूतां तदेव सृजति प्रभुः पायत्तेष तपत्तेष वर्षत्तेष गभस्तिभिः एष सुप्तेषु जागर्ति भूतेषु परिनिष्ठितः एष चैवाग्निहोत्रं च फलं चैवाग्निहोत्रिणां वेदाशकृतवश्चैव क्रतूनां फलमेव च यानि कृत्यानि लोकेषु सर्व एष रविः प्रभुः एनमापत्सु कृच्छ्रेषु कान्तारेषु भयेषु च कीर्तयन् पुरुषः कश्चिन् नावशीदति राघव पूजस्वेनमैकाग्रो देवदेवं जगत्पतिम् एतत्त्रिगुणितं जपत्वा युद्धेषु विजयस्यसि अस्मिन् क्षणे महाबाहो रावणं तं जहिष्यसि एवमुक्ता तदागस्त्यो जगाम च यथागतम् एतच्छ्रुत्वा महातेजा नष्टशोकाभवत्तदा धारयामास सुप्रीतो राघवः प्रयात्मवान् आदित्यं प्रेक्ष्य जपत्वा तु परं हर्षमवाप्नुवान् तिराच्यम्य शुचिर्भूत्वा धनुरादाय वीर्यवान् रावणं प्रेक्ष्य हृष्टात्मा युद्धाय समुपागमत् सर्वयत्नेन महता बधितश्च धृतो भवात् अथ रविर्वदन्निरीक्ष्य रामं मुदितमना परमं प्रहस्यमाणः निशिचरपति संशयं विदित्वा सुरगणमध्यगतो वचस्त्वरीति श्री आदित्याय नमः। ततो युद्धपरिश्रान्तां समरे चिन्तया स्थितां रावणं चाग्रतो दृष्ट्वा युद्धाय समुपस्थितं दैवतैष समागम्य दृष्टुमभ्यागतो रणम् उपागम्य ब्रवीद्रा मगस्तो भगवांस्तदा राम राम महाबाहो शृणु गुह्यं सनातनं येन सर्वान् नरीन् वत्स समरे विजयस्यसि आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनं जयावहं जपे नित्यं मक्षयं परमं शिवं सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमनम् आयुर्वर्धनमुत्तमं रश्मिमन्तं समुद्यन्तं देवासुरनमस्कृतं पूजयस्व विशस्वन्तं भास्करं भुवनेश्वरं सर्वदेवात्मको हेषा तेजस्वी रश्मिभावनः एष देवासुरगणा लोकान् पाति गभस्तिभिः एष ब्रह्मा च विष्णुश्च शिवः स्कन्दा प्रजापतिः महेन्द्रो धनदः कालो यमः सोमो ह्यमां पतिः पितरो वशवो साध्या हशनो मरुतो मनुः वायुर्वहिनिः प्रजाप्राणा ऋतुकर्ता प्रभाकरः आदित्यः सविता सूर्यः खगः पूषा गभस्तिमान् सुवर्णसदृशो भानुर्हिरण्यरेता दिवाकरः
हरिदश्वः सहस्रार्चिः सप्तसप्तिर्मरीचिमान् तिम्रोन्मथनः शम्भुस्त्वष्टा मार्तण्डको शुभान् हिरण्यगर्भः शिशिरस्तपनो भास्करो रविः अग्निगर्भोदिते पुत्रः शङ्खः शिशिरनासनः व्योमनाथस्तमोभेदी ऋक्यजुः शामपारगः धनवृष्टिरपामित्रो विन्ध्यवीथिप्लवङ्गमः आतपी मण्डली मृत्युः पिङ्गलः सर्वतापनः कविर्विश्वो महातेजा रक्तः सर्वभवोद्भवः नक्षत्रग्रहताराणाम् अधिपो विश्वभावनः तेजसामपि तेजस्वी द्वादशात्मन्नमोऽस्तु ते नमः पूर्वाय गिरये पश्चिमायाद्रये नमः ज्योतिर्गणानां पतये दीनाधिपतये नमः जयाय जयभद्राय हरश्वाय नमो नमः नमो नमः सहस्रांशो आदित्याय नमो नमः नमोग्राय वीराय शारंगाय नमो नमः नमः पद्मप्रबोधाय मार्तण्डाय नमो नमः ब्रह्मेशानाच्युतेशाय सूर्यादित्यवर्चसे भास्वते सर्वभक्षाय रौद्राय वपुषे नमः तमोघ्नाय हिमघ्नाय शत्रुघ्नायामितात्मने कृतघ्नाय देवाय ज्योतिषां पतये नमः तप्तचामीकराभाय वहनै विश्वकर्मणे नमस्तमोभिनिघ्नाय रुचये लोकसाक्षिणे नाशयत्तेष वैभूतां तदेव सृजति प्रभुः पायत्तेष तपत्तेष वर्षत्तेष गभस्तिभिः एष सुप्तेषु जागर्ति भूतेषु परिनिष्ठितः एष चैवाग्निहोत्रं च फलं चैवाग्निहोत्रिणां वेदाशकृतवश्चैव क्रतूनां फलमेव च यानि कृत्यानि लोकेषु सर्व एष रविः प्रभुः एनमापत्सु कृच्छ्रेषु कान्तारेषु भयेषु च कीर्तयन् पुरुषः कश्चिन् नावशीदति राघव पूजस्वेनमैकाग्रो देवदेवं जगत्पतिम् एतत्त्रिगुणितं जपत्वा युद्धेषु विजयस्यसि अस्मिन् क्षणे महाबाहो रावणं तं जहिष्यसि एवमुक्ता तदागस्त्यो जगाम च यथागतम् एतच्छ्रुत्वा महातेजा नष्टशोकाभवत्तदा धारयामास सुप्रीतो राघवः प्रयात्मवान् आदित्यं प्रेक्ष्य जपत्वा तु परं हर्षमवाप्नुवान् तिराच्यम्य शुचिर्भूत्वा धनुरादाय वीर्यवान् रावणं प्रेक्ष्य हृष्टात्मा युद्धाय समुपागमत् सर्वयत्नेन महता बधितश्च धृतो भवात् अथ रविर्वदन्निरीक्ष्य रामं मुदितमना परमं प्रहस्यमाणः निशिचरपतिसंशयं विदित्वा सुरगणमध्यगतो वचस्त्वरीति श्री आदित्याय नमः। ततो युद्धपरिश्रान्तां समरे चिन्तया स्थितां रावणं चाग्रतो दृष्ट्वा युद्धाय समुपस्थितं दैवतैष समागम्य दृष्टुमभ्यागतो रणम् उपागम्य ब्रवीद्रा मगस्तो भगवांस्तदा राम राम महाबाहो शृणु गुह्यं सनातनं येन सर्वान् नरीन् वत्स समरे विजयस्यसि आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनं जयावहं जपे नित्यं मक्षयं परमं शिवं सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं
चिन्ताशोकप्रशमनम् आयुर्वर्धनमुत्तमम् रश्मिमन्तां समुद्यन्तं देवासुरनमस्कृतं पूजयस्व विशस्वन्तं भास्करं भुवनेश्वरं सर्वदेवात्मको हेषा तेजस्वी रश्मिभावनः एष देवासुरगणा लोकान् पाति गभस्तिभिः एष ब्रह्मा च विष्णुश्च शिवः स्कन्दः प्रजापतिः महेन्द्रो धनदः कालो यमः सोमो ह्यमां पतिः पितरो वशवो साध्या हशनो मरुतो मनुः वायुर्वहिनिः प्रजाप्राणा ऋतुकर्ता प्रभाकरः आदित्यः सविता सूर्यः खगः पूषा गभस्तिमान् सुवर्णसदृशो भानुर्हिरण्यरेता दिवाकरः हरिदश्वः सहस्रार्चिः सप्तसप्तिर्मरीचिमान् तिम्रोन्मथनः शम्भुस्त्वष्टा मार्तण्डको शुभान् हिरण्यगर्भः शिशिरस्तपनो भास्करो रविः अग्निगर्भोदिते पुत्रः शङ्खः शिशिरनाशनः व्योमनाथस्तमो भेदी ऋक्यजुः शामपारगः धनवृष्टिरपामित्रो बिन्दुवीथिप्लवङ्गमः आतपी मण्डली मृत्युः पिङ्गलः सर्वतापनः कविर्विश्वो महातेजा रक्तः सर्वभवोद्भवः नक्षत्रग्रहताराणाम् अधिपो विश्वभावनः तेजसामपि तेजस्वी द्वादशात्मन्नमोऽस्तु ते नमः पूर्वाय गिरये पश्चिमायाद्रये नमः ज्योतिर्गणानां पतये दीनाधिपतये नमः जयाय जयभद्राय हरश्वाय नमो नमः नमो नमः सहस्रांशो आदित्याय नमो नमः नमोग्राय वीराय शारङ्गाय नमो नमः नमः पद्मप्रबोधाय मार्तण्डाय नमो नमः ब्रह्मेशानाच्युतेशाय सूर्यादित्यवर्चसे भास्वते सर्वभक्षाय रौद्राय वपुषे नमः तमोघ्नाय हिमघ्नाय शत्रुघ्नायामितात्मने कृतघ्नाय देवाय ज्योतिषां पतये नमः तप्तचामीकराभाय वहनै विश्वकर्मणे नमस्तमोभिनिघ्नाय रुचये लोकसाक्षिणे नाशयत्तेष वैभूतां तदेव सृजति प्रभुः पायत्तेष तपत्तेष वर्षत्तेष गभस्तिभिः एष सुप्तेषु जागर्ति भूतेषु परिनिष्ठितः एष चैवाग्निहोत्रं च फलं चैवाग्निहोत्रिणां वेदाशकृतवश्चैव क्रतूनां फलमेव च यानि कृत्यानि लोकेषु सर्व एष रविः प्रभुः एनमापत्सु कृच्छ्रेषु कान्तारेषु भयेषु च कीर्तयन् पुरुषः कश्चिन् नावशीदति राघव पूजस्वेनमैकाग्रो देवदेवं जगत्पतिम् एतत्त्रिगुणितं जपत्वा युद्धेषु विजयस्यसि अस्मिन् क्षणे महाबाहो रावणं तं जहिष्यसि एवमुक्ता तदागस्त्यो जगां च यथागतम् एतच्छ्रुत्वा महातेजा नष्टशोकाभवत्तदा धारयामास सुप्रीतो राघवः प्रयात्मवान् आदित्यं प्रेक्ष्य जपत्वा तु परं हर्षमवाप्नुवान् तिराच्यम्य शुचिर्भूत्वा धनुरादाय वीर्यवान् रावणं प्रेक्ष्य हृष्टात्मा युद्धाय समुपागमत् सर्वयत्नेन महता बधितश्च धृतो भवात् अथ रविर्वदन् निरीक्ष्य रामं
मुदितमना परमं प्रहस्यमाणः निशिचरपतिसंशयं विदित्वा शूरगणमध्यगतो वचस्त्वरीति। श्री आदित्याय नमः। ततो युद्धपरिश्रान्तां समरे चिन्तया स्थितां रावणं चाग्रतो दृष्ट्वा युद्धाय समुपस्थितं दैवतैष समागम्य दृष्टुमभ्यागतो रणम् उपागम्य ब्रवीद्रा मगस्तो भगवांस्तदा राम राम महाबाहो शृणु गुह्यं सनातनं येन सर्वान् नरीन् वत्स समरे विजयस्यसि आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनं जयावहं जपे नित्यं मक्षयं परमं शिवं सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमनम् आयुर्वर्धनमुत्तमं रश्मिमन्तं समुद्यन्तं देवासुरनमस्कृतं पूजयस्व विशस्वन्तं भास्करं भुवनेश्वरं सर्वदेवात्मको हेषा तेजस्वी रश्मिभावनः एष देवासुरगणा लोकान् पाति गभस्तिभिः एष ब्रह्मा च विष्णुश्च शिवः स्कन्दः प्रजापतिः महेन्द्रो धनदः कालो यमः सोमो ह्यमां पतिः पितरो वशवो साध्या हशनो मरुतो मनुः वायुर्वहिनिः प्रजाप्राणा ऋतुकर्ता प्रभाकरः आदित्यः सविता सूर्यः खगः पूषा गभस्तिमान् सुवर्णसदृशो भानुर्हिरण्यरेता दिवाकरः हरिदश्वः सहस्रार्चिः सप्तसप्तिर्मरीचिमान् तिम्रोन्मथनः शम्भुस्त्वष्टा मार्तण्डको शुभान् हिरण्यगर्भः शिशिरस्तपनो भास्करो रविः अग्निगर्भोदिते पुत्रः शङ्खः शिशिरनाशनः व्योमनाथस्तमो भेदी ऋक्यजुः शामपारगः धनवृष्टिरपामित्रो विन्ध्यवीथिप्लवङ्गमः आतपी मण्डली मृत्युः पिङ्गलः सर्वतापनः कविर्विश्वो महातेजा रक्तः सर्वभवोद्भवः नक्षत्रग्रहताराणाम् अधिपो विश्वभावनः तेजसामपि तेजस्वी द्वादशात्मन्नमोऽस्तु ते नमः पूर्वाय गिरये पश्चिमायाद्रये नमः ज्योतिर्गणानां पतये दीनाधिपतये नमः जयाय जयभद्राय हरश्वाय नमो नमः नमो नमः सहस्रांशो आदित्याय नमो नमः नमोग्राय वीराय सारंगाय नमो नमः नमः पद्मप्रबोधाय मार्तण्डाय नमो नमः ब्रह्मेशानाच्युतेशाय सूर्यादित्यवर्चसे भास्वते सर्वभक्षाय रौद्राय वपुषे नमः तमोघ्नाय हिमघ्नाय शत्रुघ्नायामितात्मने कृतघ्नाय देवाय ज्योतिषां पतये नमः तप्तचामीकराभाय वहने विश्वकर्मणे नमस्तमोभिनिघ्नाय रुचये लोकसाक्षिणे नाशयत्तेष वैभूतां तदेव सृजति प्रभुः पायत्तेष तपत्तेष वर्षत्तेष गभस्तिभिः एष सुप्तेषु जागर्ति भूतेषु परिनिष्ठितः एष चैवाग्निहोत्रं च फलं चैवाग्निहोत्रिणां वेदाशकृतवश्चैव क्रतूनां फलमेव च यानि कृत्यानि लोकेषु सर्व एष रविः प्रभुः एनमापत्सु कृच्छेषु कान्तारेषु भयेषु च
कीर्तयन् पुरुषः कश्चिन् नावशीदति राघव पूजस्वेनमैकाग्रो देवदेवं जगत्पतिम् एतत्त्रिगुणितं जपत्वा युद्धेषु विजयस्यसि अस्मिन् क्षणे महाबाहो रावणं तं जहिष्यसि एवमुक्ता तदागस्त्यो जगाम च यथागतम् एतच्छ्रुत्वा महातेजा नष्टशोकाभवत्तदा धारयामास सुप्रीतो राघवः प्रयात्मवान् आदित्यं प्रेक्ष्य जपत्वा तु परं हर्षमवाप्नुवान् तिराच्यम्य शुचिर्भूत्वा धनुरादाय वीर्यवान् रावणं प्रेक्ष्य हृष्टात्मा युद्धाय समुपागमत् सर्वयत्नेन महता बधितश्च धृतो भवात् अथ रविर्वदन् निरीक्ष्य रामं मुदितमना परमं प्रहस्यमाणः निशिचरपति संशयं विदित्वा सुरगणमध्यगतो वचस्त्वरीति श्री आदित्याय नमः। ततो युद्धपरिश्रान्तं समरे चिन्तया स्थितं रावणं चाग्रतो दृष्ट्वा युद्धाय समुपस्थितं दैवतैष समागम्य दृष्टुमभ्यागतो रणम् उपागम्य ब्रवीद्रा मगस्तो भगवांस्तदा राम राम महाबाहो शृणु गुह्यं सनातनं येन सर्वान् नरीन् वत्स समरे विजयस्यसि आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनं जयावहं जपे नित्यं मक्षयं परमं शिवं सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमनम् आयुर्वर्धनमुत्तमं रश्मिमन्तं समुद्यन्तं देवासुरनमस्कृतं पूजयस्व विशस्वन्तं भास्करं भुवनेश्वरं सर्वदेवात्मको हेषा तेजस्मी रश्मिभावनः एष देवासुरगणा लोकान् पाति गभस्तिभिः एष ब्रह्मा च विष्णुश्च शिवः स्कन्दा प्रजापतिः महेन्द्रो धनदः कालो यमः सोमो ह्यमांपतिः पितरो वशवो साध्या हशनो मरुतो मनुः वायुर्वहिनिः प्रजाप्राणा ऋतुकर्ता प्रभाकरः आदित्यः सविता सूर्यः खगः पूषा गभस्तिमान् सुवर्णसदृशो भानुर्हिरण्यरेता दिवाकरः हरिदश्वः सहस्रार्चिः सप्तसप्तिर्मरीचिमान् तिम्रोन्मथनः शम्भुस्त्वष्टा मार्तण्डको शुभान् हिरण्यगर्भः शिशिरस्तपनो भास्करो रविः अग्निगर्भोदिते पुत्रः शङ्खः शिशिरनाशनः व्योमनाथस्तमो भेदी ऋक्यजुः शामपारगः धनवृष्टिरपामित्रो विन्ध्यवीथिप्लवङ्गमः आतपी मण्डली मृत्युः पिङ्गलः सर्वतापनः कविर्विश्वो महातेजा रक्तः सर्वभवोद्भवः नक्षत्रग्रहताराणाम् अधिपो विश्वभावनः तेजसामपि तेजस्वी द्वादशात्मन्नमोऽस्तु ते नमः पूर्वाय गिरये पश्चिमायाद्रये नमः ज्योतिर्गणानां पतये दीनाधिपतये नमः जयाय जयभद्राय हरश्वाय नमो नमः नमो नमः सहस्रांशो आदित्याय नमो नमः नमोग्राय वीराय सारंगाय नमो नमः नमः पद्मप्रबोधाय मार्तण्डाय नमो नमः ब्रह्मेशानाच्युतेशाय सूर्यादित्यवर्चसे भास्वते सर्वभक्षाय
रौद्राय वपुषे नमः तमोघ्नाय हिमघ्नाय शत्रुघ्नायामितात्मने कृतघ्नाय देवाय ज्योतिषां पतये नमः तप्तचामीकराभाय वहनै विश्वकर्मणे नमस्तमोभिनिघ्नाय रुचये लोकसाक्षिणे नाशयत्येष वैभूतां तदेव सृजति प्रभुः पायत्येष तपत्येष वर्षत्येष गभस्तिभिः एष सुप्तेषु जागर्ति भूतेषु परिनिष्ठितः एष चैवाग्निहोत्रं च फलं चैवाग्निहोत्रिणां वेदाशकृतवश्चैव क्रतूनां फलमेव च यानि कृत्यानि लोकेषु सर्व एष रविः प्रभुः एनमापत्सु कृच्छ्रेषु कान्तारेषु भयेषु च कीर्तयन् पुरुषः कश्चिन् नावशीदति राघव पूजस्वेनमैकाग्रो देवदेवं जगत्पतिम् एतत्त्रिगुणितं जपत्वा युद्धेषु विजयस्यसि अस्मिन् क्षणे महाबाहो रावणं तं जहिष्यसि एवमुक्ता तदागस्त्यो जगाम च यथागतम् एतच्छ्रुत्वा महातेजा नष्टशोका भवत्तदा धारयामास सुप्रीतो राघवः प्रयात्मवान् आदित्यं प्रेक्ष्य जपत्वा तु परं हर्षमवाप्नुवान् तिराच्यम्य शुचिर्भूत्वा धनुरादाय वीर्यवान् रावणं प्रेक्ष्य हृष्टात्मा युद्धाय समुपागमत् सर्वयत्नेन महता बधितश्च धृतो भवात् अथ रविर्वदन्निरीक्ष्य रामं मुदितमना परमं प्रहस्यमाणः निशिचरपति संशयं विदित्वा सुरगणमध्यगतो वचस्त्वरीति श्री आदित्याय नमः ततो युद्धपरिश्रान्तां समरे चिन्तया स्थितां रावणं चाग्रतो दृष्ट्वा युद्धाय समुपस्थितं दैवतैष समागम्य दृष्टुमभ्यागतो रणम् उपागम्य ब्रवीद्रा मगस्तो भगवांस्तदा राम राम महाबाहो शृणु गुह्यं सनातनं येन सर्वान् नरीन् वत्स समरे विजयस्यसि आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनं जयावहं जपे नित्यं मक्षयं परमं शिवं सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमनम् आयुर्वर्धनमुत्तमं रश्मिमन्तं समुद्यन्तं देवासुरनमस्कृतं पूजयस्व विशस्वन्तं भास्करं भुवनेश्वरं सर्वदेवात्मको हेषा तेजस्मी रश्मिभावनः एष देवासुरगणा लोकान् पाति गभस्तिभिः एष ब्रह्मा च विष्णुश्च शिवः स्कन्दः प्रजापतिः महेन्द्रो धनदः कालो यमः सोमो ह्यमां पतिः पितरो वशवो साध्या हशनो मरुतो मनुः वायुर्वहिनिः प्रजाप्राणा ऋतुकर्ता प्रभाकरः आदित्यः सविता सूर्यः खगः पूषा गभस्तिमान् सुवर्णसदृशो भानुर्हिरण्यरेता दिवाकरः हरिदश्वः सहस्रार्चिः सप्तसप्तिर्मरीचिमान् तिम्रोन्मथनः शम्भुस्त्वष्टा मार्तण्डको शुभान् हिरण्यगर्भः शिशिरस्तपनो भास्करो रविः अग्निगर्भोदिते पुत्रः शङ्खः शिशिरनाशनः व्योमनाथस्तमो भेदी ऋखयजुः शामपारगः धनवृष्टिरपामित्रो बिन्दुवीथिप्लवङ्गमः
आतपी मण्डली मृत्युः पिङ्गलः सर्वतापनः कविर्विश्वो महातेजा रक्तः सर्वभवोद्भवः नक्षत्रग्रहताराणाम् अधिपो विश्वभावनः तेजसामपि तेजस्वी द्वादशात्मन्नमोऽस्तु ते नमः पूर्वाय गिरये पश्चिमायाद्रये नमः ज्योतिर्गणानां पतये दीनाधिपतये नमः जयाय जयभद्राय हरश्वाय नमो नमः नमो नमः सहस्रांशो आदित्याय नमो नमः नमोग्राय वीराय शारंगाय नमो नमः नमः पद्मप्रबोधाय मार्तण्डाय नमो नमः ब्रह्मेशानाच्युतेशाय सूर्यादित्यवर्चसे भास्वते सर्वभक्षाय रौद्राय वपुषे नमः तमोघ्नाय हिमघ्नाय शत्रुघ्नायामितात्मने कृतघ्नाय देवाय ज्योतिषां पतये नमः तप्तचामीकराभाय वहनै विश्वकर्मणे नमस्तमोभिनिघ्नाय रुचये लोकसाक्षिणे नाशयत्तेष वैभूतां तदेव सृजति प्रभुः पायत्तेष तपत्तेष वर्षत्तेष गभस्तिभिः एष सुप्तेषु जागर्ति भूतेषु परिनिष्ठितः एष चैवाग्निहोत्रं च फलं चैवाग्निहोत्रिणां वेदाशकृतवश्चैव क्रतूनां फलमेव च यानि कृत्यानि लोकेषु सर्व एष रविः प्रभुः एनमापत्सु कृच्छ्रेषु कान्तारेषु भयेषु च कीर्तयन् पुरुषः कश्चिन् नावशीदति राघव पूजस्वेनमैकाग्रो देवदेवं जगत्पतिम् एतत्त्रिगुणितं जपत्वा युद्धेषु विजयस्यसि अस्मिन् क्षणे महाबाहो रावणं तं जहिष्यसि एवमुक्ता तदागस्त्यो जगाम च यथागतम् एतच्छ्रुत्वा महातेजा नष्टशोकाभवत्तदा धारयामास सुप्रीतो राघवः प्रयात्मवान् आदित्यं प्रेक्ष्य जपत्वा तु परं हर्षमवाप्नुवान् तिराच्यम्य शुचिर्भूत्वा धनुरादाय वीर्यवान् रावणं प्रेक्ष्य हृष्टात्मा युद्धाय समुपागमत् सर्वयत्नेन महता बधितश्च धृतो भवात् अथ रविर्वदन्निरीक्ष्य रामं मुदितमना परमं प्रहस्यमाणः निशिचरपति संशयं विदित्वा सुरगणमध्यगतो वचस्त्वरीति श्री आदित्याय नमः ततो युद्धपरिश्रान्तां समरे चिन्तया स्थितां रावणं चाग्रतो दृष्ट्वा युद्धाय समुपस्थितं दैवतैष समागम्य दृष्टुमभ्यागतो रणम् उपागम्य ब्रवीद्रा मगस्तो भगवांस्तदा राम राम महाबाहो शृणु गुह्यं सनातनं येन सर्वान् नरीन् वत्स समरे विजयस्यसि आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनं जयावहं जपे नित्यं मक्षयं परमं शिवं सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमनम् आयुर्वर्धनमुत्तमं रश्मिमन्तं समुद्यन्तं देवासुरनमस्कृतं पूजयस्व विशस्वन्तं भास्करं भुवनेश्वरं सर्वदेवात्मको हेषा तेजस्मी रश्मिभावनः एष देवासुरगणा लोकान् पाति गभस्तिभिः एष ब्रह्मा च विष्णुश्च
शिवः स्कन्दः प्रजापतिः महेन्द्रो धनदः कालो यमः सोमो ह्यमां पितरो वशवो साध्या हशनो मरुतो मनुः वायुर्वहिनिः प्रजाप्राणा ऋतुकर्ता प्रभाकरः आदित्यः सविता सूर्यः खगः पूषा गभस्तिमान् सुवर्णसदृशो भानुर्हिरण्यरेता दिवाकरः हरिदश्वः सहस्रार्चिः सप्तसप्तिर्मरीचिमान् तिम्रोन्मथनः शम्भुस्त्वष्टा मार्तण्डको शुभान् हिरण्यगर्भः शिशिरस्तपनो भास्करो रविः अग्निगर्भोदिते पुत्रः शङ्खः शिशिरनाशनः व्योमनाथस्तमो भेदी ऋक्यजुः शामपारगः धनवृष्टिरपामित्रो बिन्दुवीथिप्लवङ्गमः आतपी मण्डली मृत्युः पिङ्गलः सर्वतापनः कविर्विश्वो महातेजा रक्तः सर्वभवोद्भवः नक्षत्रग्रहताराणाम् अधिपो विश्वभावनः तेजसामपि तेजस्वी द्वादशात्मन्नमोऽस्तु ते नमः पूर्वाय गिरये पश्चिमायाद्रये नमः ज्योतिर्गणानां पतये दीनाधिपतये नमः जयाय जयभद्राय हरश्वाय नमो नमः नमो नमः सहस्रांशो आदित्याय नमो नमः नमोग्राय वीराय सारंगाय नमो नमः नमः पद्मप्रबोधाय मार्तण्डाय नमो नमः ब्रह्मेशानाच्युतेशाय सूर्यादित्यवर्चसे भास्वते सर्वभक्षाय रौद्राय वपुषे नमः तमोघ्नाय हिमघ्नाय शत्रुघ्नायामितात्मने कृतघ्नाय देवाय ज्योतिषां पतये नमः तप्तचामीकराभाय वहने विश्वकर्मणे नमस्तमोभिनिघ्नाय रुचये लोकसाक्षिणे नाशयत्तेष वैभूतां तदेव सृजति प्रभुः पायत्तेष तपत्तेष वर्षत्तेष गभस्तिभिः एष सुप्तेषु जागर्ति भूतेषु परिनिष्ठितः एष चैवाग्निहोत्रं च फलं चैवाग्निहोत्रिणां वेदाशकृतवश्चैव क्रतूनां फलमेव च यानि कृत्यानि लोकेषु सर्व एष रविः प्रभुः एनमापत्सु कृच्छ्रेषु कान्तारेषु भयेषु च कीर्तयन् पुरुषः कश्चिन् नावशीदति राघव पूजस्वेनमैकाग्रो देवदेवं जगत्पतिम् एतत्त्रिगुणितं जपत्वा युद्धेषु विजयस्यसि अस्मिन् क्षणे महाबाहो रावणं तं जहिष्यसि एवमुक्ता तदागस्त्यो जगां च यथागतम् एतच्छ्रुत्वा महातेजा नष्टशोकाभवत्तदा धारयामास सुप्रीतो राघवः प्रयात्मवान् आदित्यं प्रेक्ष्य जपत्वा तु परं हर्षमवाप्नुवान् तिराच्यम्य शुचिर्भूत्वा धनुरादाय वीर्यवान् रावणं प्रेक्ष्य हृष्टात्मा युद्धाय समुपागमत् सर्वयत्नेन महता बधितश्च धृतो भवात् अथ रविर्वदन्निरीक्ष्य रामं मुदितमना परमं प्रहस्यमाणः निशिचरपति संशयं विदित्वा सुरगणमध्यगतो वचस्त्वरेति श्री आदित्याय नमः।